नमस्कार मित्रों। पितृपक्ष का प्रारंभ हो चुका है और पितृपक्ष में अपने पितरों को प्रसन्न करने के लिए पितृ स्तोत्र का पाठ प्रतिदिन अवश्य ही करना चाहिए। आज की इस एक वीडियो में हम आपको व्यासकृत, महात्मा रुचिकृत तथा ब्रह्माकृत पितृ स्तोत्र का पाठ कराएंगे। इसी के साथ साथ इसी वीडियो में 100 श्राद्धों के तथा समस्त तीर्थों के स्नान के बराबर फल देने वाले दिव्य स्वधा स्तोत्र का भी पाठ कराएंगे। तो इस वीडियो को ध्यान से अपने पितरों को याद करते हुए जरूर सुनिएगा और अंत में पितृदेवताभ्यो नमः तथा स्वधा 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 3 बार अवश्य ही लिखिएगा। तो चलिए हम पितृ स्तोत्र का पाठ करते हैं। श्री व्यासकृत पितृस्तोत्रम् जाबालिरुवाच गुरुन्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यञ्च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। श्रीरुचिकृत पितृस्तोत्रम्। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च
सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमेदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वा रत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः
पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम् श्रीरुचिकृतपितृस्तोत्रम् रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः श्रीब्रह्माकृतं पितृस्तोत्रम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञता दिवाञ्छितम्
नानापकर्मं कृत्यापि यस्तोति पितरं सुतः सध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वा रत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेन ननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। श्रीरुचिकृतपितृस्तोत्रम्। रुचिरुवाच अर्चितानाममूर्तानां
पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिभ्योस्तथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमेदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्यां त्वं
द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। श्रीरुचिकृतपितृस्तोत्रम्। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिभ्योस्ततथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा
नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमेदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वा रत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्वेवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता
स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। श्रीरुचिकृतपितृस्तोत्रम्। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं
ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थं स्नानं तपो होम जयादितस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्।